क्षम्यतां किञ्चित् कनेक्षन् समस्या जाता। हाँ हाँ एकनिमेषः। तर्हि किमुक्तं तत्र मया एकपदा अस्ति सा एकपदागमा सा विद्या। एकनिमेषः एकनिमेषः। पुनरपि वदामि तत्र तस्य अर्थवादरूपाणि स्वविकल्पजाः। क्षम्यताम् अग्रिमश्लोकः। एकपदागमा विद्या एव सत्या विशुद्धिः इति बुधैः उक्ताः इति तस्य समन्वयः। इति बुधैः उक्ताः। बुधैः इत्युक्ते बुधैः इति अस्माभिः अध्याहारः करणीयः। बुधैः इति पदं तत्र नास्ति। बुधैः इति किं करणीयं भवति? अस्माभिः अध्याहारः करणीयः। तर्हि तस्य आशयः कः अस्ति? वयं वस्तुतः एतस्य आशयः नाम व्याकरणमेव वस्तुतः शब्दब्रह्मरूप विषयः। यद् व्याकरणमस्ति तत्र किमस्ति? तत्र कस्यापि केनापि सह विरोधः नास्ति। तादृश एकपदागमा विद्या सा एव वस्तुतः सत्या इति अन्ततो गत्वा तत्र रागद्वेषादिरहितं केनापि सह पश्यतु। अन्यदर्शनेषु किमस्ति? परस्परविरोधः अस्ति। मम मतं सत्यं भवतः मतं सत्यम् इति। अत्र तथा नास्ति। तत्र तदेव वदति सः। तत्र नादस्वरूपं प्रणवम् ओङ्कारं बोधयन् अस्ति एतत् शास्त्रं। तेन कारणेन व्याकरणदर्शनमेव वस्तुतः रागद्वेषादिरहितं तत्र विशुद्धा विद्या इति भर्तृहरिः अनेन श्लोकेन उपस्थापयितुम् इच्छति। कारण सा विद्या ओङ्कारादागता, एकपदादागता। तत्र समन्वयः भवति। तत्र किमस्ति? तत्र व्याकरणस्य विषयः नाम किमस्ति? श्रवणेन्द्रियस्य विषयः यः वैखरीरूपः शब्दः श्रवणेन्द्रियस्य विषयः भवति। यदा वयं ह्यः अपि उक्तवन्तः परा, पश्यन्ति, मध्यमा, वैखरी इति तत्र एवं भेदाः भवन्ति। परा, पश्यन्ति, मध्यमा, वैखरी इति भेदाः भवन्ति। तर्हि तत्र श्रवणेन्द्रियस्य विषयभूताः वैखरीरूपाः। तत्र पुनः प्रकृतिप्रत्ययविभागः, तत्र पुनः उत्सर्ग अपवादभेदः। महाभाष्यस्य पस्पशान्निकं स्मरतु। महाभाष्यस्य पस्पशान्निके अस्ति प्रकृतिप्रत्ययभेदाः भवन्ति, उत्सर्ग अपवादरूपेण प्रतिपादयन्ति। तर्हि एतत् सर्वं व्याकरणशास्त्रस्य विषयः। तर्हि एतत् सर्वं व्याकरणशास्त्रस्य बाह्यरूपमस्ति। व्याकरणशास्त्रस्यापि रूपद्वयम्। एकं बाह्यरूपं नाम यद्वयम् इदानीं पठामः। यदा अष्टाध्यायी अस्ति तत्र प्रकृतिप्रत्ययविभागाः भवन्ति, उत्सर्गसूत्राणि भवन्ति, अपवादसूत्राणि भवन्ति। एतत् सर्वं वैखरीविषयः बाह्यरूपमस्ति व्याकरणशास्त्रस्य। तदनन्तरं पुनः आन्तरिकं शब्दब्रह्मसाक्षात्कारस्य प्रधानं क्रियमाणम् अपरा एका शक्ति अपि व्याकरणशास्त्रे अस्ति। तद् भिन्नं। तर्हि बाह्यरूपमपि अस्ति व्याकरणस्य, आन्तरिकं रूपमपि अस्ति व्याकरणस्य। द्वयमस्ति तत्र। तर्हि तत्र वैखरीतः मध्यमां प्रति, मध्यमातः पश्यन्तीं प्रति, पश्यन्तीतः पुनः परां प्रति एवं गच्छति। अर्थात् वैखरी इति बाह्यरूपं,
ततः किञ्चित् अन्तः गच्छति चेत् मध्यमा, ततः पुनः किञ्चित् अग्रे गच्छति चेत् पश्यन्ति, तदनन्तरं पुनः अग्रे गच्छति चेत् एवं परावस्था इति साधकस्य प्रवासः अस्ति। अत्र वैखरीतः कियत्पर्यन्तं? परापर्यन्तं, परावस्था पर्यन्तं। परावस्था इत्युक्ते तत्र शब्दब्रह्मणा सह सायुज्यं भवति इत्यर्थः। यदा वयं स महान् देवः मर्त्यानाविवेश इति वयं कुत्र पठितवन्तः? यदा अन्तिमवर्गे वयं पठितवन्तः चत्वारः अस्य शृङ्गाः इत्यत्र, तत्र महाभाष्यस्य श्लोकं वयं मन्त्रं पठितवन्तः। तत्र यदा वयं शब्दब्रह्मणा सह सायुज्यं प्राप्नुमः इति, तर्हि पश्यन्तीतः अग्रे वैखरीतः पुनः मध्यमा, मध्यमातः पुनः पश्यन्तीतः परा इति वयं व्याकरणशास्त्रद्वारापि एकस्य साधकस्य प्रवासः तत्र अस्ति इति। सा एव विद्या सत्या इति आचार्यस्य मतं। तेन कारणेन अग्रे व्याकरणं तु विद्यानामपि विद्या इति अग्रे प्रतिपादयति। अत्र एकं वाक्यं भवन्तः जानन्ति, व्याकरणशास्त्रे किं भवति? एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः किं भवति इति, तत्र किं भवति? स्वर्गे लोके च कामधुक् भवति इति अस्ति। व्याकरणशास्त्रस्य महत्त्वं कथमस्ति इति, एकः शब्दः सम्यक् ज्ञातः सुष्ठु प्रयुक्तः किं भवति? स्वर्गे लोके च कामधुक् भवति, स्वर्गे लोके च कामधुक् भवति इति अस्ति। तर्हि तत्र एतादृशमस्ति तत्र व्याकरणशास्त्रं। तर्हि व्याकरणशास्त्रमेव तत्र तादृशं व्याकरणशास्त्रमेव अभीष्टं साधयति इति एतस्य श्लोकस्य कारिकायाः आशयः। तर्हि तत्र स्पष्टमुक्तं, पुनरेकवारं पश्यामः। तत्र प्रणवरूपेण युक्ता तत्र प्रणवरूपेण युक्ता विद्या एव सत्या इति। पश्यतु कथम् अन्वयः। तत्र प्रणवरूपेण युक्ता विद्या एव सत्या, विद्यायाः सा विद्या एव व्याकरणविद्या एव सत्या। तर्हि तत्र सा विद्या एव सत्या चेत् कीदृशी विद्या? एकपदागमा विद्या। एकपदागमा विद्या इत्युक्ते कः अर्थः? एकस्मिन् वा समन्वयं करोति इति। तत्र पूर्वमुक्तं मया, एकं पदं प्रणवरूपम् आगमः बोधकं यस्याः सा इति। सा एकपदा विद्या, एकपदागमा। पुनः द्वितीयं विशेषणं किमस्ति? सर्ववादा विरोधिनी, सर्ववादा विरोधिनी इति। तर्हि एतद्वयं विद्यायाः विशेषणं। किं किं? त्रयमपि। तत्र विद्या इत्यस्य विशेषणत्रयं। प्रणवरूपेण युक्ता विद्या, सर्ववादा विरोधिनी विद्या, एकपदागमा विद्या एव निर्धारणं करोति आचार्यः। एव सत्या, अन्यत् किमपि सत्यं नास्ति। तर्हि सा विद्या का? सा विद्या व्याकरणविद्या, व्याकरणशास्त्रं। सा एव सत्या, सा विद्या एव सत्या, विशुद्धिः इति किम् उक्ता? कैः उक्ता? बुधैः उक्ता इत्यर्थः। बुधैः उक्ता इत्यर्थः। तर्हि आचार्यः अन्ततो गत्वा तत्र समन्वयं कर्तुं प्रयत्नं करोति प्राप्त्युपायस्य। अस्माकं पञ्चमकारिकातः दशमकारिकापर्यन्तम् अस्माकं विषयः कः? ब्रह्मप्राप्त्युपायः तस्य प्रतिमा इति अस्ति। तर्हि इदानीम् आचार्यः ब्रह्मप्राप्त्युपायं प्रति आगच्छति। तर्हि एकनिमेषः। तर्हि एवमस्ति। एतत् इदानीम् अस्माभिः तत्र इदानीम् एतावत् समन्वयं कृतवान् आचार्यः। इत्युक्ते एषा विद्या वस्तुतः
विशुद्धा विशुद्धिः अनन्तरं विशुद्धिः इति तत्र उक्ता इति समन्वयं करोति। तर्हि एतस्मिन् प्रकरणे इतोपि एकः श्लोकः, एका कारिका अस्ति। तद् वस्तुतः अग्रे गच्छामः वयम्। इदानीं तत्र भिन्नभिन्न आचार्याणाम् अत्र मतानि सन्ति, परन्तु एतत् सर्वम् अहं विवरणं करोमि चेत् एषः विषयः समाप्तः न भवति। तेन कारणेन तत्र अग्रिमं एतस्य पूर्णविवरणं जातम्। इदानीम् एकवारम् एतां कारिकां वयं पठामः। तत् पठित्वा अग्रिमकारिकां प्रति गच्छामः। पठामि अहं। सत्याविशुद्धिस्तत्रोक्ता सत्याविशुद्धिस्तत्रोक्ता विद्यैवैकपदागमा विद्यैवैकपदागमा एकत्विनां द्वैतिनां च क्षम्यतां युक्ता प्रणवरूपेण सर्ववादाविरोधिनी सर्ववादाविरोधिनी विद्या एव इति उक्तम्। अग्रे अग्रिम कारिका तत्र किं प्रतिपादयति इत्युक्ते सर्वेपि विद्याभेदाः वेदादेव इति प्रतिपादयितुम् आरम्भं करोति आचार्यः। किमस्ति? किं बहुना, भवन्तः पश्यन्तु, तत्र अवतारिकां पश्यन्तु। किं बहुना सर्वेपि विद्याभेदाः वेदादेव इत्याह। अर्थात तत्र किमस्ति? सर्वेपि विद्याभेदाः वेदादेव, अर्थात शब्दब्रह्मणः एव इति। शब्दब्रह्मणः एव वेदमित्युक्ते शब्दब्रह्म इति वयं पूर्वम् उक्तवन्तः। शब्दब्रह्म एव वेदस्य प्रतिमा, शब्दब्रह्मणः प्रतिमा श्रुतिः इति वयं पूर्वम् उक्तवन्तः। भवन्तः स्मरन्ति, पञ्चमकारिकायां वयम् उक्तवन्तः प्राप्त्युपायो अनुकारश्च तस्य वेदो महर्षिभिः एकोप्यनेकवर्त्मेव समाम्नात पृथक् पृथक् इति वयं तत्र दृष्टवन्तः। तर्हि तदेव तत्र इदानीम् अन्ततो गत्वा अत्र समन्वयं करोति। पदच्छब्दं पश्यामः। विधातुः तस्य लोकानाम् अङ्कोपाङ्कनिबन्धनाः विद्याभेदाः प्रतायन्ते ज्ञानसंस्कारहेतवः इति तत्र पदच्छेदः। विधातुः तस्य लोकानाम् अङ्कोपाङ्कनिबन्धनाः विद्याभेदाः प्रतायन्ते ज्ञानसंस्कारहेतवः इति पदच्छेदः। तत्र एतस्य अन्वयं पश्यामः। इदानीं लोकानाम् इत्युक्ते तत्र जगतः इत्यर्थः। लोकानाम् इत्युक्ते अत्र जगतः इत्यर्थः। लोकानां विधातुः इति। लोकस्य कश्चन विधाता अस्ति, अर्थात् सर्वव्यवस्थापकः कोऽपि अस्ति। तत्र सर्वस्रष्टा कोऽपि अस्ति, अन्यथा एतत् न चलति। तर्हि तस्य व्यवस्थापकः कोऽपि अस्ति एव। तस्य किं वदामः वयं? तं विधाता इति वयं वदामः। तस्य अर्थात् सर्वसृष्टि स्थिति संहारादीनामपि नियन्ता इत्यर्थः विधाता इत्युक्ते। विधाता इत्युक्ते कः अर्थः? सृष्टि स्थिति संहारादीनां नियन्ता अथवा सर्वव्यवस्थापकः। तस्य विधातुः तस्य। तर्हि लोकानां विधाता, लोकानां विधातुः, षष्ठी एकवचनम्, अर्थात् जगतः विधातुः इत्यर्थः। जगतः विधातुः तस्य प्रणवस्य इत्यर्थः। तस्य प्रणवरूपस्य वेदस्य इत्यर्थः। लोकानां विधातुः तस्य प्रणवरूपस्य इत्युक्ते लोकानाम् अथवा जगतः विधाता अस्ति प्रणवः। जगतः
विधाता अस्ति प्रणवः तस्य इति अर्थः। लोकानां विधातुः तस्य किमस्ति अङ्गोपाङ्गनिबन्धनाः इति। तत्र पूर्णं तस्य अङ्गोपाङ्गनिबन्धनानि। अङ्गानि नाम विधयः, भिन्न भिन्न विधयः भवन्ति, भिन्न भिन्न शास्त्रेषु भिन्न भिन्न विधयः भवन्ति अङ्गानि। उपाङ्गानि नाम मन्त्राः, अर्थवादः, उपनिषदः इत्यादयः निबन्धनं मूलं येषां ते उपाङ्गानि। तत्र तत्र किमस्ति तत्र उपाङ्गानि अङ्गानि इति। अङ्गानि इति तत्र एकं तु अङ्गानि इति भिन्न भिन्न विधयः, उपाङ्गानि इति तत्र मन्त्र अर्थवाद उपनिषदादयः इति एकं व्याख्यानम्। अपरं व्याख्यानं नाम अङ्गानि इत्युक्ते वेदाङ्गानि, व्याकरणं, शिक्षा, निरुक्तं, कल्पः, ज्योतिषं, छन्दशास्त्राणि इति अपरं व्याख्यानम् अङ्गस्य। अङ्गोपाङ्गनिबन्धनाः इति उक्तं खलु। अङ्गैः अङ्गानि उपाङ्गानि निबन्धनं मूलं येषां ते इति अङ्गोपाङ्गनिबन्धनाः। तर्हि तत्र अङ्गानि इत्युक्ते व्याकरण, शिक्षा, निरुक्त, कल्प, ज्योतिष, छन्दशास्त्राणि। उपाङ्गानि नाम पुराण, न्याय, मीमांसा, धर्मशास्त्राणि इत्यादयः। तर्हि एताः निबन्धनाः इति। तत्र किं किम् अस्ति पुनरेकवारं वदामि। अङ्गोपाङ्गनिबन्धनाः, तस्य अङ्गोपाङ्गनिबन्धनाः। लोकानां विधातुः तस्य अङ्गोपाङ्गनिबन्धनाः। अङ्गानाम् उपाङ्गनिबन्धनाः ज्ञानसंस्कारहेतवः इति। ज्ञानस्य संस्कारस्य च हेतवः इत्यर्थः। ज्ञानं, ज्ञानं नाम सम्यक् ज्ञानं, संस्कारः नाम पुरुषसंस्कारः। ज्ञानस्य तथा सम्यक् ज्ञानस्य संस्कारस्य च किं भवति तत्र विद्याभेदाः। विद्याभेदाः इत्युक्ते ज्ञानशाखाः। विद्याभेदाः इत्युक्ते व्याकरणादयः ज्ञानशाखाः प्रतायन्ते। प्रतायन्ते इत्युक्ते विस्तृताः भवन्ति इत्यर्थः। विस्तृताः भवन्ति इत्यर्थः। आशयः किमस्ति? एतस्य प्रपञ्चस्य प्रकृति नाम वेदः। वेदः नादात्मकः, नादात्मकं शब्दतत्त्वम् अस्ति। एतस्य प्रपञ्चस्य प्रकृति नाम वेदः। वेदं वेदः वेदो नाम शब्दात्मकं तत्त्वमस्ति। तस्मिन् वेदे किं किं भवन्ति? भिन्न भिन्न विधयः भवन्ति। अर्थात् अङ्गानि, अङ्गाः अङ्गानि विधयः भवन्ति। उपाङ्गानि नाम मन्त्र अर्थवाद उपनिषदादि भवन्ति। एतेषां स्थानमस्ति एतत्। अन्यथा अपरं व्याख्यानं नाम अङ्गानि नाम व्याकरण, शिक्षा, निरुक्त, कल्प, ज्योतिष, छन्दशास्त्राणि इति अङ्गानि। पुराण, न्याय, मीमांसा, धर्मशास्त्राणि इति तत्र उपाङ्गानि एतद् भवन्ति। एवम् एतैः सह अङ्गोपाङ्ग निबन्धनाः भवन्ति एतत्। तर्हि तादृश किमस्ति अङ्गोपाङ्ग निबन्धनाः एषा अस्ति इत्यर्थः। तर्हि तस्माद् वस्तुतः एवम् एतादृशाद् वेदाद् किं भवन्ति? भिन्न भिन्न रूपेण विद्याभेदाः, व्याकरणादयः भेदाः किं भवति? प्रति विस्तृताः भवन्ति। विस्तृताः भवन्ति इत्यर्थः। विस्तृताः भवन्ति इत्युक्ते तत्र ततः एव प्रतायन्ते इति उक्तम्। अर्थात् विद्याभेदाः, व्याकरणादयः विद्याभेदाः एतस्मादेव वेदाद् किं भवति? प्रतायन्ते, विस्तृताः भवन्ति इति एतस्य सामान्यतः एतस्य आशयः। तर्हि
तावदेव अत्र एतद् वक्तव्यमस्ति। अन्ततो गत्वा आचार्यः अत्र पञ्चकारिकासु तत्र आगत्य पञ्चसु कारिकासु आचार्यः वेदस्य प्राप्त्युपायः अर्थात् शब्दब्रह्मणः प्राप्त्युपायः तत्र एकं वाक्यम् अहं वदामि, एकं श्लोकं वदामि, पश्यतु। तत्र एवमस्ति, मनुस्मृतौ एकं वाक्यमस्ति, सर्वेषां तु सनामानि कर्माणि च पृथक् पृथक् वेदशब्देभ्य एव आदौ पृथक् संस्थाश्च निर्ममे इति मनुस्मृति। तत्र तस्य वेदस्य महत्त्वं प्रतिपादयति। कथमस्ति तत्र सर्वेषां तु नामानि कर्माणि च पृथक् पृथक् भिन्नं भवति, परन्तु वेदशब्देभ्य एव आदौ पृथक् संस्थाश्च निर्ममे इत्युक्ते तत्र नामानि इत्युक्ते घटपटादि संज्ञाः, कर्माणि अध्ययनादीनि, पृथक् संस्थाः लौकिकी व्यवस्थाः, घटनिर्माणं कुलालस्य, पटनिर्माणं कुविन्तस्य इत्यादिका वेदशब्देभ्यः एव कृताः इति मनुस्मृतौ वदति। एवं भिन्न भागेषु वेदस्य प्रशंसा कृता अस्ति इत्याशयः। तर्हि तादृश स्थितिः अस्ति वेदस्य इति, तदेव विद्याभेदाः प्रतायन्ते इति एतस्य आशयः। तावदेव एतस्य विषये विवरणं करणीयमस्ति। वयम् एकवारं तत्र श्लोकं पठित्वा अद्य अत्र वयं तिष्ठामः। अहं पठामि, भवन्तः अपि पठन्तु। विधातुस्तस्य लोकानां अङ्गोपाङ्गनिबन्धनाः विद्याभेदा प्रतायन्ते ज्ञानसंस्कारहेतवः। अन्वयक्रमम् एकवारं अपि मनसि स्थापयतु। लोकानां विधातुः तस्य अङ्गोपाङ्गनिबन्धनाः ज्ञानसंस्कारहेतवः विद्याभेदाः। विद्याभेदाः इत्यस्य विशेषणमस्ति ज्ञानसंस्कारहेतवः अङ्गोपाङ्गनिबन्धनाः विद्याभेदाः प्रतायन्ते। कस्य तस्य प्रतायन्ते भिन्नभिन्नरूपेण इति। तर्हि इदानीं प्रथमकारिकातः चतुर्थकारिकापर्यन्तं शब्दब्रह्मणः स्वरूपं वयं दृष्टवन्तः। पञ्चमकारिकातः कियत्पर्यन्तम्? इदानीं दशमकारिकापर्यन्तं वेदब्रह्म शब्दब्रह्मणः प्राप्त्युपायः, शब्दब्रह्मणः प्रतिमा च उक्तवन्तः। इदानीम् इतः अग्रे एकादशतमकारिकातः द्वाविंशतितमकारिकापर्यन्तं व्याकरणप्रयोजनं प्रतिपादयति। वेदानां वयं जानीमः, वेदानां तत्र मुखं व्याकरणं स्मृतम् इति अस्ति। अर्थात् व्याकरणशास्त्रं मुखमस्ति वेदस्य इति। तर्हि मुखं व्याकरणं स्मृतम् इति अस्ति। तस्मिन् विषये अग्रिमे वर्गे प्रतिपादयामि। तत्र तस्य व्याकरणस्य प्रयोजनानि इदानीम् अग्रे प्रतिपादयति। एकादशतमकारिकातः द्वाविंशतितमकारिकापर्यन्तम् एकादशकारिकाः तस्य प्रतिपादनं भवति। अस्तु, तर्हि वयम् अत्र इदानीं समापयामः।